श्री व्यूहलक्ष्मी नमो नमः श्री लक्ष्मी पद्मावती समेत श्रीवासस्वामिनः अभिमन्त्राराधन्तरस्तमन्दीदामतिधारास्यान्ततः तरस्तमन्दीदामति विश्वावै तपसूरामर्त्यस्ते जमसः तरस्तमन्दीदामति नाययो चिन्तनं सहस्राणि दत्महे तरस्तमन्दीदामति पवित्रवसिदारम्भसा विष्णुद्रोमशिवैष्णवशिष्टमे त्वां तदस्य प्रियामविपाद अस्यां नरो यत्र देवयवो मदन्ति गुरुक्रमस्य दैवन्दरिता विष्णो पदे परमे मत्प्रवृत्तः प्रतत्तिष्ठुस्तवते वीर्याय भृगोळवीरत्वचरागिरिष्टाः यस्योर्हृत्रिषु विक्रमणेषु अधिच्छयन्ति भुवनानि विश्वाः परोमात्रया तनुपामुखान्ते महित्वमन्वश्रवन्ति उपेते विद्वरदिशे पृथिव्याः विष्णोदेवत्वं परमश्च विश्चे विचक्रमे पृथिवीं मेषयेतां क्षेत्राय विष्णुर्मनुषेधश्चन्द्रवासस्य कीरयोजनासः उरुक्षतकं कृतनिमाचकारः चित्रेवः पृथिवीं मेषयेतां विचक्रमे ततश्चलं महित्वा प्रतिष्ठुदस्तु नवधस्तदीयां पेषक्विष्टिः पूषं जातमकृतः तेन देवाय जन्धाम् साध्यावृषयस्त्रियेद तस्माज्जज्ञा सर्वहुतः सम्मृतं बृहदाज्यं पशुस्तामुश्चक्रेवायव्यान् आरण्यान् ग्राम्यास्तेद यदस्तस्मादजायत तस्मादस्मा अजायन्धाम् एके चोपयागतः गावो हजग्निवे तस्माज्जाता अजामयः यत्पुरुषः कावूरुपादा विध्ययते ब्राह्मणस्य मुखमाहीत बाहुराधिन्यत्पुटः ऊरुदुश्च यद्वैश्यः अज्ञागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षा सूर्यो अजायत कादिन्द्रश्चाग्निश्चान् प्राणाद्वा इह भवति निचीनाघतनिस्यन्धिवेदसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमोर्जाय ब्राह्मये अजं ब्राह्मं जनयन्तः देवा अग्रे तत्प्रवन् यस्त्वैवं ब्राह्मणा विद्याद तस्य देवा असंविज्ञाय गातं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ॐ पञ्जिगातु भेषजं शञ्जो अस्तथात् उच्चोर्मुक्षय्यमामृतात् ईहानः सर्वविद्यानाम् ईश्वरः सर्वभूतानाम् अद्वितीयो भवोद्भवाय ईशा ईहित्रे भूर्भुवस्सुमरीषाय लोकानाम् ईमायते वामदेवाय नमः नमस्ते रुद्रमन्यव उतोत इषवे नमः मूर्च्छवे स्वाहा मूर्च्छवे स्वाहा प्राणानां ग्रन्थिरसि रुद्रो माभिशान्तकः हरे विजाजलिः इन्द्र इवेह ध्रुवश्रेष्ठेः राष्ट्रमुदारयः इन्द्रायेण मदीधरध्रुवं ध्रुवेण तस्मै देवा धूपां सदविनो दिव्यधूपादिवासिताः पूता ब्रह्म पवित्रेण पूता सूर्यस्य रश्मिभिः इमे धूपां सदविनो दिव्यधूपादिवासिताः गोविंद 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 अच्छा भूर्भुवस्सुर श्री श्रीनिवासस्वामिनः भक्तोपचार पहले वेदना ना वासुदेवाय धीमहि तन्नो प्रचोदयात् ओम महादेव्यै च विष्णुपत्नीतधीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाक्षराख्ये राज्योपचार भक्तोपचार छत्रं समर्पयामि चामरं समर्पयामि आन्दोलिकादिरजगततरुणशिबिकाश्वादिविहारादि समर्पयामि श्री वैकुंठ विराटाय स्वामी पुष्करणीधरे
रमायास्तु वेङ्कटेशाय मङ्गलम् मङ्गलानां निवासाय दिव्यसूर्यस्थिताय च अशेषभक्तसम्पूजिताय श्रीनिवासाय मङ्गलम् शरणं पवित्रं रैलं विधानं कपुरं घोषेत्वन् भूयत्तराय ते नमो नमः। ॐ मङ्गलानां नित्यपुष्करणे निवासाय वराहक्षेत्रविभूषिताय च श्रीनिवासस्वरूपाय ते विष्णुवे मम मङ्गलम्। मङ्गलाशासनमदेव